ఓం నమః ఓం శ్రీ వారాహి దేవ్యై నమ కీర్తి ప్రతిష్టలను సిరి సంపదలను జనాల్ని ఆకర్షించే శక్తిని ప్రసాదించే శ్రీ వస్యవారాహి స్తోత్రం ఈ వస్యవారాహి స్తోత్రాన్ని ప్రతినిత్యం వినడం వల్ల ముందుగా ఈ వీడియోకి ఒక లైక్ చేసి నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి శ్రీ వస్యవారాహి స్తోత్రం अस्य श्रीवस्य वाराहि स्तोत्रमहामन्त्रस्य नारदऋषिः अनुष्टुप्छन्दः श्रीवस्य वाराही देवता ऐं बीजं क्लीं शक्तिः ग्लौं कीलकं मम सर्ववशार्थे जपे विनियोगः ऐश्वढा सर्ववस्यवा राहि मम सर्ववशङ्करी कुरु कुरुटहटः ऐश्वरूढे रक्तवर्णे स्मितसौम्यमुकाम्भुजे राज्यस्त्री सर्वजन्तूनां वशीकरणनायिके वशीकरणकार्यार्थं पुरा देवेन निर्मितं तस्माध्वस्य वाराहि सर्वान्मेव वस्त्रं धान्यं महावसो मह्यं ददाति वाराहि यता त्वं वशमानय अन्तर्बहिश्च मनसि व्यापारेषु सभासु च यता मामेवं ततावश्यं वशं कुरु चामरं दोलिकां छत्रं राजचिह्ननि अभीष्टं सम्प्रदो राज्यं यता देवी वशं कुरु मन्मथस्मरणाद्रामारतिर्यातु माया सह स्त्रीरत्नेषु महत्प्रेमा तथा मृगपक्षादयः सर्वे मां दृष्ट्या प्रेममोहितः अनुगच्छति मामेव त्वत्प्रसादा कुरु वशीकरणकार्यार्थं यत्र यत्र प्रयुञ्जति सम्मोहनार्थं त्वत् तत्कार्यं तत्र कर्षय वशमस्तीति चैवात्रा वश्यकार्येषु दृश्यते तथा मां कुरु वाराहि वस्यकार्या प्रदर्शय वशीकरणबाणास्त्रं भक्त्या पद्धिनिवारणं वाराहि जगत्सर्वं वशं कुरु स्तोत्रमिदं देव्या त्रिसन्ध्यं यः पटी नरः अभीष्टं प्राप्नुयाद्भक्तो रमां राज्यं यथापि वः इति अधर्वशिकायां वश्यवाराहि स्तोत्रं सम्पूर्णम् न वीडियो कनक न తప్పకుండా లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి ఓం నమో వారాహి దేవ్యై నమ అని కామెంట్ చేయండి